స్టార్ట్. అందరికీ నమస్కారం. నా పేరు షణ్ముఖ. నేను ఇప్పుడు 8వ తరగతిలో చదువుకుంటున్నాను. మా నాన్న పేరు రాజా, అమ్మ పేరు దీప్తి, భగవద్గీత టీచర్ పేరు మాధవిలత. నేను ఇప్పుడు 17వ చాప్టర్ చదవబోతున్నాను. అథ సప్తదశోధ్యాయ శ్రద్ధాత్రైర్విభాగయోగः. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावज सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान्यक्षे रक्षांसि राजसाः प्रेतान् भूतगणान् चान्ये भ- प्रेतान् भूतगणान् चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं त्यक्त्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्तुबलारोग्य सुखप्रीतिविवर्धनः रस्या सिद्धा स्थिरा सत्याः आहारा सात्विकप्रियाः कत्वं ललवनात् कृष्ण तीक्ष्णरूक्ष्णविदायिनः आहारा राजसश्रेष्ठाः दुःखशोकामय यात यातयामं गतरसं पूति पर्युषितं च यत् उच्छिष्टं पचामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धायत फलं दम्भार्थमपि सैवत युज्यते भरतश्रेष्ठ तैयज्ञं विद्धि राजसं विधिहीनमसृष्टानां मन्त्रहीनमदक्षिणम् मंत्रहीनमदक्षिणम् मंत्र मंत्रहीनमदक्षिणम् శ్రద్ధ. श्रद्धा विरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य इज्यष्टे सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योचादनार्थं वा तत्तामसमुदाहृतं यत्तु प्रत्युपकारार्थं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानं दीयतेनुपकारिणे ब्रह्म అపాత్రేభ్యశ్చ అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ पात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश यज्ञाश विहिता पुरा तान् तस्मान् तस्माद्योमित्युदाहृत्य यज्ञदाप यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्द पार्थ युज्यते यज्ञे तपसि दाने च स्थिति सदिति चोच्यते
कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तत्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रिविभाग योगो नाम सप्तदशोऽध्यायः। షణ్ముఖ 17వ శ్లోకం ఒకసారి చదువు. శ్రద్ధయా श्रद्धया పరయా परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। గుడ్, వెరీ గుడ్ నాన్న, చాలా బాగా చెప్పావు షణ్ముఖ. ఫస్ట్ చాప్టర్ కానీ ఇచ్చేసేయాలి ఇలాగే, ఓకేనా? ఓకే మ్యామ్. ఓకే, వెరీ గుడ్ నాన్న.